त्र्यम्बके देवि नारायणि नमोऽस्तु ते। उमामहेश्वराभ्यां नमः। सजीवरन्दराभ्यां नमः। श्री सीतारामाभ्यां नमः। महाजनेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। अयं मुहूर्तः सुमुहूर्तास्तु। प्राणानायं यावत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः। ॐ भूं भुवः ओं सुवः ओं महः ओं धरः ओं तपः ओं सत्यं ओं दच्च पितर्वरेण्यं भर्गो देवस्य धीमहि। मापोज्योतिरशोमृतं ब्रह्मभूर्भवश्वरो मम उपात्तदुर्दक्षेद्वारा परमेश्वर प्रियत्यर्थं शुभाभ्यां शुभेशो भरे मुहूर्ते श्रीमहाविष्णुराज्ञेय प्रोत्मानस्याद्य अद्य ब्रह्मणः द्वितीयपरार्धे वैवस्वतमन्वन्तरे कलियुगे जम्बोद्वीपे भरतवर्षे भरतखण्डे दक्षिणदिग्भागे श्रीशैलस्यैशान्यप्रदेशे गोदावरीयोर्मध्यदेशे आग्नेयकोणे आन्ध्रदेशे समस्त ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्वावसुनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे शुक्लपक्षे एकादश्यायां वासरः भृगुवासर प्रयुक्ते शुभयोग शुभकरण एवं गणविशेषण विशिष्टायां यजमानस्य गोत्रस्य नामधेवत्या परशुवगोत्रोद्भवीं श्रीमहाकाली महालक्ष्मी महासरस्वती नामधेवत्या ఆయుష్యాభివృద్ధ్యర్థం చెప్పండి. మమ కాలసర్పాది దోషజనిత జనిష్యమాణ సర్వోపద్రవ నాశనార్థం నిజకుల ఆచార అనుష్ఠాన పుత్రమిత్ర తాత్పర్య కళత్ర భ్రాతృ బాంధవ దాస దాసీజన సహిత విమల విజ్ఞాన సంపన్న నానావిధ సౌఖ్య అనుభవ సిద్ధ్యర్థం స్థూల సూక్ష్మ శరీర ప్రజాధిష్ఠిత కార్మిక మయీ కాణవోత్థిత కాయక వాచిక శేషపాప నివృత్త్యర్థం అనేక జన్మ సహస్రాణు భూయామ ఆధ్యాత్మిక ఆదిభౌతిక దైవిక దుఃఖత్రయ నివృత్త్యర్థం సర్వపాప నివారణార్థం అనేక దర్శపూర్ణ మాసాగ్ని అతిరాత్ర ఆప్తోర్యోమ పౌండరీక వాజపేయాది శతాద్వర సంపూర్ణ సకలఫల నివారణార్థం మమ కోటి సువర్ణదాన కోటి సువర్ణదాన పంచసహస్ర గోదాన సువర్ణ శృంగాలంకృత ధేనూదాన సవత్సకోటి సుశీల గోదాన.